विष्णोः आज्ञया प्रवर्तमानस्य ब्रह्मणः द्वितीयार्धे श्वेतवराहकल्पे वैवस्वतान्तरे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य नैऋति प्रदेशे कावेरी कपिलानद्योः मध्यदेशे भगवते आलये समस्त देवता गोब्राह्मण हरिहर श्री सद्गुरु दिव्यचरण सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन प्रभवादि षष्टि संवत्सराणां मध्ये श्रीमत् क्रोधिनाम संवत्सरे दक्षिणायने शरदृतौ कार्तिकमासे शुक्लपक्षे अष्टम्यां तिथौ स्थिरवासरे श्रवणा नक्षत्रे वृद्धियोगे विष्ठि उपरि भवकरणे एवं गुण विशेषण विशिष्टायां शुभतिथौ श्री परमेश्वरं उद्दिश्य श्री परमेश्वर प्रीत्यर्थं అందరూ కూడా మీ గోత్రములను నక్షత్రాన్ని రాశులను ప్రేరులని తెలుసుకోండి. అందరూ కూడా ನಿಮ್ಮ గోత్రವನ್ನು నక్షత్రವನ್ನು రాశిಯನ್ನು ಹೆಸರುಗಳನ್ನು మనసులో ಹೇಳ್ಕೊಳ್ಳಿ. ಹಸ್ತ ನಕ್ಷತ್ರೇ ಕನ್ಯಾ ರಾಶೌ ಜಾತಾನಾಂ ಭಾರದ್ವಾಜ ಗೋತ್ರೋದ್ಭವಾನಾಂ ಅಸ್ಮತ್ಸಂಸ್ಕೃತಾನಾಂ ಶ್ರೀ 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 ಗಣಪತಿ ಸಚ್ಚಿದಾನಂದ ಸ್ವಾಮಿ ಶ್ರೀ ಚರಣಾನಾಂ आयुरारोग्य ऐश्वर्यार्थम ಎಲ್ಲರೂ ಕೂಡ ಹೇಳಿ अस्माकं सह कुटुंबानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं श्री गोविन्दस्य नारायणस्य नित्य अनुग्रह सिद्ध्यर्थं श्री गोदेवता उद्दिश्य श्री गोपूजा श्री सद्गुरुमुखेन समाचरिष्ये. श्री महागणपति प्रार्थना करिष्ये. ओं गणानां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनं. श्री महागणपतये नमो नमः. ध्यानम्. ओं नमो गोभ्यः श्रीमतीभ्यः सौरभेयीभ्यः एव च नमो ब्रह्मसुताभ्यश्च पवित्राभ्यो नमो नमः. नवमङ्गेषु तिष्ठन्ति भुवनानि चतुर्दश यस्मात् तस्मात् शिवं मे स्यादिह लोके वरत्य च. श्रीगोमात्रे नमो नमः. ध्यायामि ध्यानं समर्पयामि. हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः. आगच्छ देवि कल्याणी शुभां पूजां गृहाणि च. वत्सेन सहितां त्वाम् अहं देवीम् आवाहयाम्यहम्. श्रीगोमात्रे नमो नमः. आवाहनं समर्पयामि. ॐ ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयन्नामश्वं पुरुषाणहम्. नानारत्नसमायुक्तं कार्तस्वरविभूषणं सुखनं तेन यादस्ताङ्गं नमो भगवते वासुदेवाय. श्रीगोमात्रे नमो नमः. भवत्खचितसिंहासनं समर्पयामि. ॐ शतपूर्वां रथमध्यां हस्त्या रक्षबोधिनीं श्रियन्देवी उपक्वये श्रीर्मा देवी दुषदा. सर्वहिते पवित्रे पापनाशिनी गृह्णीष्व
स्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियम् वासुदेवाय ओम श्री गोमास्ते महापादारविन्दय पाद्यं समर्पयामि अर्घ्यम् ओम सर्वदेवमये देवी सर्वतीर्थमये शुभे गृहाणार्घ्यं मया दत्तं सौरभेयि नमोऽस्तु ते चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे भगवते वासुदेवाय श्री गोमात्रे नमः हस्तयोः अर्घ्यमर्पयामि दशुर्वीर्यं देहस्थितानि रुद्राणि शङ्करस्य सदा प्रिया हेतुरूपेण सा देवी मम पापं यतोऽहतु आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽतबिल्वः तस्य फलानि तपसा न दन्तु मायान्तराय भगवते वासुदेवाय श्री गोमात्रे नमो नमः हेतुकाचमनीयं समर्पयामि सर्वलोकेषु या च देवेश्वरस्थिता हेतुरूपेण सा देवी मम पापं व्यपोहतु जातो वनस्पतिस्तव वृक्षोऽतबिल्वः तस्य फलानि तपसा न दन्तु मायान्तराय लक्ष्मीर्मोष्ठाभयोस्तानपूर्ते दधातना महेरणाय चक्षसे यो शिवतमोरसस्य भाग्यते नः शरीरमादरः तस्मात् शिक्षया यज्ञता आपो जनयशाचः भगवते वासुदेवाय श्री गोमात्रे नमो नमः स्नानं परिकल्पयामि वस्त्रम् आच्छादनं गवे सद्यां सम्यक् शुद्धं सुशोभनं सुरभिवक्त्रवस्त्रधारेण प्रीयवान् परमेश्वरी देवसकीर्तिष्ठानिनासः राजतोस्मिरास्मेऽस्मिन् कीर्तिवृद्धिं ददातु मे ॐ नमो भगवते वासुदेवाय श्री गोमात्रे नमो नमः वस्त्रं परिकल्पयामि धारणानन्तरं शुद्धाचमनीयं समर्पयामि उपवीतं सर्वदेवमये देवी वस्त्रोपवीतं च समर्पयामि सर्वदेवमये देवी नूतनं चन्द्रसंयुगं ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाण्यगिसमे भगवते वासुदेवाय श्री गोमात्रे नमो नमः दिव्यश्रीचन्दनं समर्पयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमचूर्णं समर्पयामि सुमङ्गली सौभाग्यस्येषद्वायाथास्तं विपरेतना शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तु ते नित्यपुषाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियम् भगवते वासुदेवाय श्री गोमात्रे नमो नमः श्रीचन्द्रं समर्पयामि गन्धद्रव्ये ओमकर्णित्राणि समर्पयामि शालीयां शुद्धवर्णांश्च हरिद्रां शिवां शुभान् शुभां स्थापये नित्यं बुधान् जगदम्बिके ॐ नमो भगवते वासुदेवाय मनसः काममागोतिं सत्यमशीमहि पशूनां रूपवर्णस्य महि श्रीश्रयतां यशः भगवते वासुदेवाय श्री गोमात्रे नमो नमः अक्षतां समर्पयामि वनमाला समर्पणं तुलसीपुष्पविस्तार पारिजातां उदयीयुतां वनमालां प्रदास्यामि गृहाण जगदीश्वरी ॐ कर्तवेन प्रजाभूतां मयि सम्भवकर्दमा श्रियं नाशय मे कुले मातरं धर्ममालिनी भगवते वासुदेवाय श्री गोमात्रे नमो नमः वनमालां समर्पयामि तथा घोरण्येषु सर्वान् देवावाहयामि
गण्डयोः मध्ये यमधर्ममावाहयामि ओष्णयोः सन्ध्याद्वयमावाहयामि ग्रीवायाम् इन्द्रमावाहयामि ऋषिदेशे रक्षामावाहयामि पुरसि साध्यानावाहयामि चतुष्पादेषु धर्ममावाहयामि पुरमध्ये गन्धर्वानावाहयामि पुराग्रे अन्नगानावाहयामि पुरपार्श्वेषु अप्सरोगणानावाहयामि पृष्ठे एकादशरुद्रानावाहयामि सर्वसन्धिषु वसूनावाहयामि श्रोणितटे विदुरनावाहयामि नामदूरे सोममावाहयामि बालेषु आदित्यरश्मीनावाहयामि मूत्रे गङ्गामावाहयामि क्षीरे सरस्वतीमावाहयामि नर्मदामावाहयामि कृताचनमावाहयामि रोमसूत्रेषु त्रिंशत्कोटिदेवता आवाहयामि उदरे पृथिवीमावाहयामि पुरोधरेषु सागरामावाहयामि नागचम्पकैः कदम्बकरवीरैः कुसुमैः शतपत्रकैः नीलाम्बुजैर्बिल्वपत्रैः रुद्ररूपिणी पूजयिष्याम्यहं भक्त्या सङ्गृहाणः शुक्राभिषेके श्रीगोमात्रे नमो नमः ॐ नमो भगवते वासुदेवाय नानाङ्गानि परिमళपुष्पाणि समर्पयामि श्रीगोमात्रे नमः ओम श्री कृष्णवल्लभाय नमः श्रीकृष्णदाय नमः ओम श्री कृष्णदाय नमः ओम श्री कृष्णतालिताय नमः ओम गोमात्रे नमः ओम कृष्णप्रियाय नमः ओम मातृप्रियाय नमः ओम गोमात्रे नमः कृष्णप्रेमाय नमः ओम गोमात्रे नमः ओम गोमात्रे नमः ओम गोमात्रे नमः ओम गोमात्रे नमः ओम श्री गोमात्रे नमः ओम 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 गोमात्रे नमः श्री
श्रीभद्रमूर्ताय नमः श्री बीजोषवरशक्ते श्री पुण्याय नमः श्री पुण्यापुण्यपरमपदाय नमः श्री भयप्रदाय नमः श्री परामोदाय नमः श्री कृतदाय नमः श्री कृतसंभवाय नमः श्री कार्तवीर्यार्जुनप्रतिहेतवे नमः श्री हेतुप्रसन्नताय नमः श्री दमदग्निकातसेवाय नमः श्री संकष्टमानसाय नमः श्री रेणुकानन्दाय नमः श्री राजरेणपालितभूतलाय नमः श्री सवत्साय नमः श्री वत्सकारात्मालिताय नमः श्री भक्तवत्सलाय नमः श्री विशदाय नमः श्री विशदाय नमः श्री हेमशोभनाय नमः श्री त्रैलोक्यवन्दिताय नमः श्री भव्याय नमः श्री भाविताय नमः श्री भक्तिनिर्भराय नमः श्री कान्ताय नमः श्री कान्तादनुशुभङ्कर्ये नमः श्री स्वरूपाय नमः श्री नवयुगाय नमः श्री अच्छाय नमः श्री कर्तुराय नमः श्री कपिलाय नमः श्री अमलाय नमः श्री साधुशीलाय नमः श्री साधुरूपाय नमः श्री साधुवृन्दक्षेत्राय नमः श्री सर्ववेदमये नमः श्री सर्वदेवरूपाय नमः श्री नमाग्ने नमो नमः अष्टोत्तरशतनामाचरणं समर्पयामि भगवते वासुदेवाय श्री गोमात्रे नमो नमः विधानि परिमलपत्रपुष्पाणि समर्पयामि धूपः उपयच्छामि महाभागे धूपोऽयं प्रतिगृह्यताम् ॐ आपस्तदन्तस्मिद्धानि चिक्ले तव समे गृहे विददेवीं मातरं श्रियं वासय मे गृहे ॐ नमो भगवते वासुदेवाय श्रीगोमात्रे नमो नमः दिव्यधूपमाघ्रापयामि यत्पुरुषं यदधो अधिधाप्य कल्पयन् मुखं विमर्शतो बाहुः केवलाघो भवति केवलादि अहं मेघस्तनयर्वर्णन्नस्मि मामदन्यहमद्निर्यान् अहगुं सदमृतो भवामि मदादित्यादि सर्वे नमन्ति हिरण्यगर्भस्समवर्तनाग्रे भूतशिरादत्पतिरेकः तस्मै देवाय हविषा विधेम भद्रं
घोरदेवीभिरेव च नमो यजमानोऽसौ आयुराशास्ते सुप्रजास्तमाशास्ते प्रजापतस्यामाशास्ते उत्तरान्देव यज्ञामाशास्ते भूयो हविष्करणमाशास्ते दिव्यन्धामाशास्ते विश्वं प्रियमाशास्ते यदनेन हविषाशास्ते तदस्यात् तदध्यात् तदस्मै देवारासन्ताम् तदग्निर्देवो देवेभ्यो वनते वयमग्नेर्मानुषाः विश्वं च वीरं च उभे च नमोऽध्यापकैः अम्मदेवानाम् यः कल्पास्येवं च नमो देवेभ्यः श्रिये जातश्रियानिर्यात् श्रियं वयो दशुभ्यो ददाति श्रियं वसानामधत्तमायं सत्यासा श्री गोमात्रे नमो नमः पुष्पाभ्यं समर्पयामि पुष्पाञ्जलिः गावो ममाग्रतः सन्तु गावो मे सन्तु पुष्पतः गावो मे सदये सत्यं गवां मध्ये वसाम्यहम् गावो मे ममाग्रतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे हृदये नित्यं गवां मध्ये वसाम्यहं सर्वदेवमये देवी सर्वदेवैः अलङ्कृते मातः नमः अभिलषितं सफलं कुरु गां पुष्पा नमस्कृत्य कुर्याच्चैव प्रदक्षिणं विमलतीर्वादेन सप्तद्वीपा वसुन्धरा मातः सर्वभूतानां गावः सर्वसुखप्रदाः वृद्धिमतां क्षता नित्यं गावः कार्याः प्रदक्षिणाः यानि कानि च पापानि जन्मान्तरकृतानि च तानि परं दर्शति प्रदक्षिणते रामोऽहम् अथर्वहम् पापासम्भवः त्रायिमां प्रयाति यथा शरणं नास्ति मे शरणं मम स्वस्मात् कारुण्यमाय संभूते सुरासुर नमस्कृते मातः मम अभिलषितं सफलं कुरु नन्दिनी ओम नमो भगवते वासुदेवाय श्री गोमात्रे नमो नमः प्रार्थनां समर्पयामि अनया ध्यानावाहनानि ఎవరైతే గోపూజ రాయించుకున్నారో పేర్లు వాళ్ళు మాత్రం ముందుకు రండి.